नारायण अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् पदिना दच्छो विरिञ्चतनयोदमनोऽस्तनूजाम् लब्ध्वा प्रसूदिमिक षोडश चाबकन्याः न्मे त्रयो दश ददौ पितृषुस्वताम् च स्वाहाम् भविर्बुचि सदीम् गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणम् नरसखम् महितानुभावम् यज्जन्मनि प्रमुदिदाः कृद पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौगाः दैत्यम् सगस्रकवचम् कवचैः परीतम् सागस्रवल्सर तबः समराभिलव्यैः पर्याय समरो भवन्तौ सिष्ठैककङ्गणममुम् निहदाम् सलीलम् अन्वाचरन्नुपदिशन्नविमोक्षधर्मम् त्वम् भ्रातृमान् बदरिकासमद्यवात्सीः शक्रोददेशमतपोबल निःसहात्मा दिव्यागना परिवृतम् प्रचिखायमारम् कामो वसन्दमलयानिलबन्धुशाली कान्दाखडाच विशिकैर्विगसद्विलासैः विद्यन्मुहुर्मुहुरकम्बमुदीच्य च त्वाम् बीतस्त्वया जगदे मृदुहासबाजा बीत्यालमङ्गज वसन्दसुराङ्गनावो मन्मानसं त्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परिदः तु वदामदैषाम् प्रादर्शयः स्वपरिचारगखादराक्षीः सम्मोहनाय मदनादयस्ते त्वद्दासिका परिमलैः किल दत्ताम् त्वया च जगृहृस्पभयैव सर्वः सुर्वासि गर्वशमनीं पुरुर्वशी ताम् दृष्टोर्वशीम् तव कदाम् च निशम्य शक्रख पर्याकुलो जनिभवन्महिमावमश्चाद् एवं प्रशान्तरमणीयतरावतारात् त्वत्त्वादिगोवरदकृष्णतनुस्त्वमेव दक्षस्तु धादुरधिलालनयारजोऽन्दो नात्यादृदस्त्वयि च कष्टमशान्दिरासीद् येन विरुद्ध स भवत्तनुमेव सर्वम् यज्ञे च वैरपि शुनेः स्वसुदाम् व्यमानीद् क्रुद्धेशमर्दिदमः स तुकृत्तशेषक देव प्रसादिदहरादददलब्धजीवः त्वत्पूरिद पुनराबशान्तिम् मरुत्पुरेश नारायणा अखिल गुरो भगवन्नमस्ते हरे कृष्णा गुरुवायरप्पा नारायणा नारायणा नारायणा